अथ श्री गणपति मंगल मालिका स्तोत्रम्। श्री गणेशाय नमः। श्रीकंठ प्रेम पुत्राय गौरी वामांगवासिने द्वात्रिंशद्रूपयुक्ताय श्री गणेशाय मंगलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पंचहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। कृष्णशृङ्गाय जिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बे यज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोधात्रे श्रीगणेशाय मङ्गलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय एकदन्ताय श्रीगणेशाय मङ्गलम्। समस्तगणनाथाय विष्णवे धूमकेतवे रक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम्। तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोदण्डरूपाय श्रीगणेशाय मङ्गलम्। कष्टहत्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम्। चिरामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्। श्रीचामुण्डा कृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्य कल्याणैश्चर्यदायिनम् श्रीमहागणनाथस्य शुभामङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीकण्ठप्रेमपुत्राय गौरी वामाङ्गवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम्। आदिपूज्याय देवाय
दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गाय जिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बे यज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोधात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय एकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे रक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थी सायमान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोदण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहत्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् चिरामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्य कल्याणैश्चर्यदायिनं श्रीमहागणनाथस्य शुभामङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय
पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गाय जिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बे यज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोधात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय एकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे रक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोदण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहत्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् चिरामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डा कृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्य कल्याणैश्चर्यदायिनं श्रीमहागणनाथस्य शुभमङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गाय जिताय
क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बे यज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोधात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय एकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे रक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थी सायमान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोदण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहत्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् चिरामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डा कृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्य कल्याणैश्चर्यदायिनं श्रीमहागणनाथस्य शुभामङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गाय जिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बे यज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय
महासेनाग्रजन्मने त्रिपुरारी वरोधात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय एकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे रक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थी सायमान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोदण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहत्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् चिरामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डा कृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्य कल्याणैश्चर्यदायिनम् श्रीमहागणनाथस्य शुभामङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गाय जिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बे यज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारी वरोधात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय
विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे रक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थी सायमान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोदण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहत्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् चिरामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डा कृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्य कल्याणैश्चर्यदायिनं श्रीमहागणनाथस्य शुभामङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गाय जिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बे यज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोधात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे रक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थी सायमान्याय सर्वविद्याप्रदायिने
वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोदण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहत्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् चिरामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डा कृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्य कल्याणैश्चर्यदायिनम् श्रीमहागणनाथस्य शुभामङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गाय जिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बे यज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोधात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे रक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोदण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहत्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे
श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् चिरामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डा कृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्य कल्याणैश्चर्यदायिनं श्रीमहागणनाथस्य शुभामङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गाय जिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बे यज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोधात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय एकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे रक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थी सायमान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोदण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहत्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् चिरामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्
श्रीचामुण्डा कृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्य कल्याणैश्चर्यदायिनं श्रीमहागणनाथस्य शुभामङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। कृष्णशृङ्गाय जिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बे यज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोधात्रे श्रीगणेशाय मङ्गलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय एकदन्ताय श्रीगणेशाय मङ्गलम्। समस्तगणनाथाय विष्णवे धूमकेतवे रक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम्। तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोदण्डरूपाय श्रीगणेशाय मङ्गलम्। कष्टहत्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम्। चिरामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्। श्रीचामुण्डा कृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्य कल्याणैश्चर्यदायिनं श्रीमहागणनाथस्य शुभामङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्।
श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने 32 श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम् लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम् द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गाय जिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बे यज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम् महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवरोधात्रे श्रीगणेशाय मङ्गलम् सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय एकदन्ताय श्रीगणेशाय मङ्गलम् समस्तगणनाथाय विष्णवे धूमकेतवे रक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोदण्डरूपाय श्रीगणेशाय मङ्गलम् कष्टहत्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम् चिरामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्य कल्याणैश्चर्यदायिनं श्रीमहागणनाथस्य शुभामङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात् इति श्रीकृष्णेन्द्ररचितं श्रीगणपतिमङ्गलमालिका स्तोत्रं सम्पूर्णम्।